षडशीतितमं दशकं 86 साल्वादिवधः भारतयुद्धञ्च। साल्वो भैष्मी विवाहे यदुबलविजितः चन्द्रचूडाद्विमानं विन्दन् सौभं समायी त्वयि वसति कुरून् त्वत्पूरीमभ्यभाङ्क्षीत् प्रद्युम्नस्तं निरुन्धन् निखिल यदुभटैः न्यग्रहीदुग्रवीर्यं तस्यामात्यं द्युमन्तं व्यजनि च समरः सप्तविंशत्यहान्तः। तावत्त्वं रामशाली त्वरितमुपगतः खण्डितप्रायसैन्यं सौभेशं तं न्यरुन्धाः स च किल गदया शार्ङ्गमभ्रंशयते मायातातं व्यहिंसीत् अपि तव पुरतः तत्त्वयापि क्षणार्धं नाज्ञायीत्याहुरेके तदिदमवमतं व्यास एव न्यषेधीत्। क्षिप्त्वा सौभं गदाचूर्णितम् उदकनिधौ मंक्षुसाल्वेऽपि चक्रेण उत्कृत्ते दन्तवक्त्रः प्रसभमभिपतन् अभ्यमुञ्चद्गदां ते कौमोदक्या हतोऽसावपि सुकृतनिधिः चैद्यवत् प्रापदैक्यं सर्वेषामेष पूर्वं त्वयि धृतमनसां मोक्षणार्थोऽवतारः। त्वय्यायातेऽथ जाते किल कुरु सदसि द्यूतके संयतायाः क्रन्धन्यायाग्नसेन्याः सकरुणमकृताः चेलमालामनन्ताम् अन्नान्तप्राप्तशर्वांशजमुनि चकित द्रौपदी चिन्तितोऽथ प्राप्तः शाकान्नमश्नन् मुनिगणमकृताः तृप्तिमन्तं वनान्ते। युद्धोद्योगेतमन्त्रे मिलति सति वृतः फल्गुनेन त्वमेकः कौरव्ये दत्तसैन्यः करिपुरमगमो दौत्यकृत् पाण्डवार्थं भीष्मद्रोणादिमान्ये तव खलु वचने धिक्कृते कौरवेण व्यावृण्वन् विश्वरूपं मुनिसदसि पुरीं क्षोभयित्वा गतो भूः। जिष्णोस्त्वं कृष्णसूतः खलु समरमुखे बन्धुघाते दयालुं खिन्नं तं वीक्ष्य वीरं किमिदमयि सखे नित्य एकोऽयमात्मा को वद्यः कोऽत्र हन्ता तदिह वधभियं प्रोज्झ्य मय्यर्पितात्मा धर्म्यं युद्धं चरेति प्रकृतिमनयथाः दर्शयन् विश्वरूपम्। भक्तो तं सेथ भीष्मे तव धरणि भरक्षेप कृत्यैकसक्ते नित्यं नित्यं विभिन्दति अयुतसमधिकं प्राप्तसादे च पार्थे निःशस्त्रत्वप्रतिज्ञां विजहदरिवरं धारयन् क्रोधशालीव आधावन् प्राञ्जलिं तं नतशिरसमथो वीक्ष्य मोदात् पागाः। युद्धे द्रोणस्य हस्ते स्थिररणभगदत्तेरितं वैष्णवास्त्रं वक्षस्याधत्तचक्रस्थगितरविमहाः प्रार्थयत् सिन्धुराजं नागास्त्रे कर्णमुक्ते क्षितिमवनमयन् केवलं कृत्तमौलिं तत्रापि पार्थं किमिव न हि भवान् पाण्डवानामकार्षीत्।
युद्धादौ तीर्थगामी स खलु हलधरः नैमिषक्षेत्रमृच्छन् अप्रत्युत्थायिसूत क्षयकृधत्तसुतं तत्पदे कल्पयित्वा यज्ञघ्नं बल्वलं पर्वणि परिदलयन् स्नाततीर्थोरणान्ते सम्प्राप्तो भीमदुर्योधन रणमंशं वीक्ष्य यातः पुरीं ते संसुप्तद्रौपदेय क्षपणहतधियं द्रौणीमेत्य त्वदुक्त्या तन्मुक्तं ब्राह्म्यमस्त्रं समहृतविजयो मौलिरत्नं च जह्रे उच्छित्यै पाण्डवानां पुनरपि च विशति उत्तरागर्भमस्त्रे रक्षन्नङ्गुष्ठमात्रः किल झठरमगाः चक्रपाणिर्विभो त्वम् धर्मौघं धर्मसूनोः अभिदधदखिलं छन्दमृत्युः स भीष्मः त्वां पश्यन् भक्तिभूम्नैव हि सपदि ययौ निष्कलब्रह्मभूयं संयाज्याथश्वमेधैः त्रिभिरतिमहितैः धर्मजं पूर्णकामं सम्प्राप्तो द्वारकां त्वं पवनपुरपते पाहि मां सर्वरोगात्। ॐ श्री हरये नमः। सदा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द नारायण अखिलगुरो भगवन् नमस्ते।